वंदे महापुरुष ते चरणारविंदम, वंदे महापुरुष ते चरणारविंदम। परम सम्माननीयाः अस्माकं केंद्रीय संस्कृत विश्वविद्यालयस्य संरक्षकाः आदरणीयाः कुलपतयः प्रोफेसर श्रीनिवास वनखेड़ी महोदयाः, अस्माकम् अस्य परिसरस्य निदेशकाः मान्याः अभिभावकाः गुरुवर्याः प्रोफेसर रमाकांत पांडे गुरुवर्याः, अस्माकं मुख्यातिथिरूपेण समागताः अस्माकम् अग्रजाः श्री जयप्रकाश गौतम महाभागाः, अस्माकं परिसरस्य सहनिदेशकाः, अस्माकं विभागस्य च अध्यक्षाः आचार्यः प्रोफेसर लीला तिवारी वर्याः, अस्य कार्यक्रमस्य समन्वयकाः मित्रवर्याः डॉक्टर रमण मिश्र महोदयाः, अत्र सौभाग्यवशात् समागताः डॉक्टर भरत बैरागी महोदयाः, अस्य परिसरस्य समिति प्राध्यापकाः छात्राः अन्ये च कर्मचारिणः नमांसि भूयांसि। इदानीम् अयं कार्यक्रमः सम्पूर्ति कार्यक्रमः अस्ति दीक्षारम्भस्य। आईटेप इत्यस्य दीक्षारम्भः इंटीग्रेटेड टीचर एजुकेशन प्रोग्राम इत्युक्ते एकीकृत शिक्षक शिक्षा कार्यक्रमः। तत्रापि बीए बीएड बीएससी बीएड बीकॉम बीएड इति भवति, अस्माकं परिसरे बीए बीएड भवति, तत्रापि माध्यमिक स्तरस्य प्रशिक्षणम्। अस्माकं विश्वविद्यालयस्य त्रिषु परिसरेषु अयं कार्यक्रमः प्रचलति। अस्माकं परिसरे 95 छात्राः प्रविष्टाः। तेषां नवप्रविष्टानां छात्राणां संस्कृत श्रवणस्य संस्कारः कथं भवेत्, अवबोधनस्य संस्कारः कथं भवेत्, आईटेप पाठ्यक्रमस्य ज्ञानम् अवबोधनं च कथं भवेत्, तदर्थं 15 दिवसीय अयं कार्यक्रमः आयोजितः। तत्र विशेषरूपेण ध्यातव्यमस्ति यत् अस्माकं मूलम् उद्देश्यं यदासीत् तत्तु संस्कृतमय वातावरणस्य निर्माणम् आसीत्। एतेषां सर्वेषां छात्राणां यत् जङ्गम दूरवाणी अस्ति मोबाइल मम प्रकोष्ठे अस्ति। 15 दिवसेषु एते छात्राः मोबाइल रहिताः आसन्। एतेषां या दिनचरी आसीत् तत्र 5 वादने जागरणं, वरुण महोदयः जागरणं कारयति स्म, महिमा महोदयः जागरणं कारयति स्म, अस्माकं शिक्षण प्रमुखः पंतोलाजी, अन्ये कनकवल्ली महोदय, गोकुलानंद तिवारी बौद्धिक प्रमुखः, एते सर्वे प्रातः 5 वादने आगत्य जागरणं कारयित्वा अनन्तरं 5:30 वादने प्रातस्मरणं, योगाभ्यासः, गीतापाठः एवं सर्वं कार्यं 6:30 वादनपर्यन्तं सर्वं भवति स्म। अस्माकम् अस्मिन् कार्यक्रमे ये शोधरताः छात्राः सन्ति, शोधार्थिनः, तेषामपि बहु अत्र सहयोगः वर्तते। ते अपि आदिनम् आरात्रि अत्रैव अस्माभिः सह आसन्। अनन्तरम् अस्माकं ये छात्राः सन्ति तेषां 7:00 कक्षा भवति स्म। तत्रापि सम्भाषण शिबिरस्यानुगुणमेव यथा वर्गः भवति संगठनेषु तथा 4 वर्गेषु विभज्य एतेषां सर्वेषां प्रशिक्षणम् अभवत्। 25 छात्राः, तत्रापि व्याकरणांशाः, सम्भाषण बिन्दूनाम् अध्यापनम्, अनन्तरम् आदर्शशिबिरं, समाजे गत्वा वयं कथं शिबिरस्य सञ्चालनं करिष्यामः तदर्थं प्रशिक्षणम् अपि अभवत्।
अनन्तरम् अस्माकं शास्त्राणि सन्ति तस्यापि वयं पठनं पाठनं च करिष्यामः। तदर्थम् अन्यच्च अस्माकं शास्त्राणि संस्कृतभाषायाम् अस्ति। तदर्थम् अस्माकं वयं संस्कृतं च जानीयुः, तस्मादेव संस्कृतस्य शिबिरस्य आवश्यकता अस्ति। ये बहिष्टात् आगताः छात्राः ते तु सम्यक्तया संस्कृतं नैव जानन्ति स्म। तेषां कृते एषः शिबिरः अत्यावश्यकः अपि आसीत्। द्वितीयः बिन्दुः मम वर्तते अस्माकं दिनचर्या अपि अस्माकं सुसंस्कृता आसीत्। कथं चेत् अस्माकं पार्श्वे दूरवाणी न आसीत्, अस्माकं महोदयः अस्माकं दूरवाणी गृहीता। तदनन्तरम् अस्माकं पार्श्वे बहु समयः आसीत्। तं समयम् उपयोगी कृत्वा वयं श्लोकान् श्रीमद्भगवद्गीता इत्यादिकं रटनं कृतवन्तः। अन्य एक बिन्दुः वर्तते मम शिक्षकाणां पाठनं। तस्मिन् अहं वदामि संस्कृतं वयम् अस्माकं वातावरणमासीत्। कथम् अस्माकं पाठनमपि अस्माकं शिक्षकाः अस्मान् पाठयन्ति संस्कृतेनैव। अर्थात् वयं तु संस्कृतं न जानीमः, परन्तु एतावत् सरलमाध्यमेन मधुरवाण्या ते अस्मान् संस्कृतं पाठयन्ति स्म, तदपि संस्कृतभाषया एव। तस्मात् अस्माकं वातावरणमपि संस्कृतमयमेव आसीत्। अन्तिमः बिन्दुः वर्तते अनुशासनपालनं समयानुवर्तिता। अहं क्षमां याचामि, एकदा मया अनुशासनं भङ्गं कृतम्। एतस्मात् शिबिरात् एषा शिक्षा ग्रहणं करोमि यत् अहम् अग्रे मम जीवने अनुशासनस्य अन्यत् समयानुवर्तितायाः पालनम् अवश्यमेव करिष्यामि। धन्यवादः। नमस्ते भगिनी, अहमस्मि श्रेष्ठा। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरे 15 दिवसात्मकं संस्कृत सम्भाषणं प्रचलति। अस्माभिः तस्मिन् शिबिरे भागं गृहीतम्। अस्मिन् शिबिरे प्रातःकालात् आरभ्य 5 आरभ्य रात्रौ 10 पर्यन्तं जागरणं, गीतापठनं, सम्भाषणं, भाषणं, लेखनं, वदनं, भोजनं, प्रातराशा, शयनं सर्वमपि संस्कृतभाषणमेव, सर्वमपि। अस्मात् कारणात् वयमपि सुसंस्कृताः अभवन् इति अहम् अनुभवामि। तथा च अस्माभिः सह ये अस्माकं प्राध्यापकाः, महोदयाः, शिक्षकाः, तेषामपि बहु योगदानमस्ति। तेषां कृते अहं हार्दिकं धन्यवादं ज्ञापयामि। वयं सर्वेपि स्वस्य यत् दूरवाणीम् अस्ति त्यक्तवन्तः। अस्मात् कारणात् अस्माकं समयस्य सदुपयोगः अपि अभवत्। प्रथमदिवसे तु सर्वेपि एवं चिन्तितवन्तः यत् दूरवाणी तु गता, रात्रौ कथं समयेन शयनं करणीयम्, इदानीं शनैः तस्य आदत् अपि अभवत्। एतस्मात् कारणात् वयं सर्वेपि इदानीं संस्कृतभाषायां वक्तुं शक्नुमः। सर्वेषां कृते धन्यवादः इत्युक्त्वा अहं विरमामि। गुरुवर्याणां नमो नमः। अत्र भोपाल परिसरे 15 दिनात्मकं दिवसं यावत् केवल संस्कृतेन वातावरणं प्रचलति। अहं यदा भोजनालयं गत्वा तत्रापि संस्कृतं, सर्वे संस्कृतेन वार्तालापं कर्तुं शक्नोमि, परन्तु अहं प्राक् केवलं संस्कृतेन वार्तालापं न कर्तुं शक्नोमि। इदानीम् अहं सुन्दरभाषया, संस्कृतमधुरभाषया इदानीम् अहं संस्कृत वार्तालापं कर्तुं शक्नोमि। यदा अहम् आगत्य अत्र तत्रैव अहं किञ्चित् संस्कृतं न जानामि, परन्तु अत्र आगत्य विचारम्भकार्ये भागनीत्वा तत्र एव इदानीं संस्कृतं सम्यक् रूपेण अहं वदामि। पुनः सर्वे गुरुवरः प्रातः 5 आरभ्य रात्रौ 10 पर्यन्तम् अभिनय आकारेण
पाठनपठनं च अत्र भवेत्। स्वल्पसमयमध्ये किमर्थम् एकः छात्रः सम्यक् रूपेण संस्कृतं वदामि एतत् पर्याय गुरुकुलपर्याय अपि मध्ये भवति। नमो नमः। धन्यवादः। ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीत मा वृथा कस्यचित् धनं। सर्वेभ्यो नमो नमः। गुरोः चरणं प्रणमामि। मम नाम भाग्यलक्ष्मी। अहम् उत्तराखण्डतः अत्र आगतवती। अहं पूर्वं सर्वकारी विद्यालयेन स्वस्य 12श कक्षायां पूर्णं कृतवती। परन्तु यदा अहम् अत्र भोपाल परिसरे एकीकृत शिक्षा कार्यक्रमे प्रवेशं ग्रहणं कृतवती, तदा अहं दृष्टवती सर्वे आचार्याः सर्वे छात्राः संस्कृतेन एव परस्परं वार्तालापं कुर्वन्ति। तदा अहं संस्कृतं न जानामि। अहं चिन्तयति अधुना मां किं भविष्यति, परञ्च अत्र श्रीनीलाभ महोदयः, श्री रमाकान्त महोदय, श्री दाताराम पाठक महोदय एवं अन्य शिक्षकगणाः छात्राणां कृते आवासीय संस्कृत शिबिरस्य सञ्चालनं कृतवन्तः। अतः अहं किञ्चित् संस्कृतं वक्तुं शक्नोमि अधुना। परञ्च अत्र एका समस्या आसीत्। शिक्षकः अस्माकं दूरवाणी मम धारणा एतद्विषये अस्ति यत् दूरवाण्याः जीवनम् आधुनिककाले सम्भवं नास्ति। अहं बहु चिन्ता कृतवती कि अधुना अहं किं करिष्यामि, परञ्च यदा दूरवाणी गता तदा अहं छात्राणां सह वार्तां कृतवती। अधुना मम पार्श्वे बहवः मित्राणि सन्ति। अहं सर्वेषां सह वार्तां कृतवती। अहं परस्परं वार्तां कथं कुर्मः एतदपि ज्ञातवती। एवं अत्र इतोपि एका समस्या आसीत्, यत्र वयं 5:15 जागरणम् आसीत्। विना दूरवाणी एतत् सम्भवः एव नास्ति। अधुना सर्वे जनाः दूरवाणी उपरि आश्रिताः सन्ति सर्वे। तो परञ्च वयं प्रातःकाले उत्थाय गीतापाठं कुर्वन्ति एवं योगाभ्यासं कुर्वन्ति। अत्र शिक्षकाः बहु सम्यक्तया पाठितवन्तः। वैदन्ती महोदय, प्रियांश महोदय एवं अन्य शिक्षकगणाः। यदा कोऽपि सन्देहः भवति ते पुनः पाठित्वा अस्माकं सन्देहं दूरीकृतवन्तः। ते यथा पाठितवन्तः, यदा कोऽपि पिता अस्ति सः स्वस्य पुत्रीं या पुत्रं पाठयति तथैव ते पाठितवन्तः। ते अभिनयस्य सह अपि पाठितवन्तः। यदा अहम् अत्र समय उपयोगं कथं करणीयम् एतदपि ज्ञातवती। पूर्वम् अहं जागरणं बहु विलम्बेन कृतवती, परञ्च तदनन्तरम् अहम् अत्र प्रातःकाले कृतवती। तदा दिनचर्या किञ्चित् सम्यक् अभवत्। अत्र महोदय प्रेरणासत्रमपि कृतवन्तः। प्रेरणासत्रे ते अस्माकं रक्ते संस्कृतस्य प्रवाहमपि कृतवन्तः। किमर्थं वदनीयम्, अस्माकम् अधुना वर्तमानकाले संस्कृतम् एतादृशी आधुनिककाले जनाः संस्कृतं वदनं न कुर्वन्ति, परञ्च किमर्थं वयं संस्कृतं वदामः एतदपि उक्तवन्तः। अस्माकं ते घोरद्वयम् अपि भाषणं दत्तवन्तः। एवं मम प्रियसत्रम् आसीत् प्रतिभाप्रदर्शनसत्रम्। तत्र वयं नाटकं, नृत्यम् एवं वादप्रतिवादप्रतियोगिता कृतवन्तः। अतः अहं किञ्चित् संस्कृतं सम्यक् वक्तुं शक्नोमि। धन्यवादः महोदय। तैः 2 weeks induction program इति स्यात्, तथा तेषां सङ्कल्पना तत्र इंडक्शन प्रोग्राम मध्ये केवलं विश्वविद्यालयस्य परिचयः, परीक्षा प्रक्रिया, प्रशासन प्रक्रिया एते सर्वं तत्र बोधनीयमासीत्। किन्तु पुनः एका समिति गठिता आचार्याणां चान्द किरण सलूजा महोदयानाम् अध्यक्षे
एन्सिटि द्वारा एव ITEP संस्कृतम् एतदर्थम् तत्र वयं यदा उपविष्टवन्तः तत्र वयम् इण्डक्शन् प्रोग्राम् इत्यस्य नाम कृतवन्तः दीक्षारम्भः इति अस्माभिः नाम संस्कृतेन ततो यदा संस्कृते ITEP भवति तर्हि तस्य नामकरणमपि संस्कृतेन स्यात् पुनश्च यत् तत्सर्वं तु अस्माभिः पूर्वमेव बोधितं वर्गादारभ्य एव विषयाणां परिचयादिकं कारितमेव आसीत् किन्तु अत्र अस्माकं ध्यानमासीत् यत् अस्माकं ये छात्राः आगच्छन्ति वस्तुतः एन्सेट् परीक्षां विलिख्य आगच्छन्ति सम्पूर्ण भारते इदानीम् अस्मिन् वर्षे 240,000 छात्राः परीक्षां निमित्तम् आवेदनं कृतवन्तः तेषु केवलं 6,000 छात्राणामेव चयनं जातं तत्रापि संस्कृतक्षेत्रे ये छात्राः सन्ति तत्र 300 एव स्थानानि तत्रापि 100 छात्राः अस्माकं परिसरे सन्ति 300 छात्राः तत्र एते छात्राणां यदा प्रवेशः केचन तु अत्र प्राक्शास्त्री मध्ये अधीयानः आसन् एव किन्तु बहवः बहिष्कारादिताः संस्कृतसम्भाषणशीलाः न आसन् अतः वर्गस्य संकल्पना यदा वर्गस्य विषयः आगतः तदा आवासीयः वर्गः स्यात् इत्यपि तत्र अस्माभिः योजना कृता आसीत् जयपुर परिसरे अस्माभिश्च योजना अपि कृता ते अपि प्रयत्नं कृतवन्तः तत्रापि प्रातः ते 8:00 सायं 7:00 यावत् तैरपि वर्गः सञ्चालितः तेषां छात्रावासव्यवस्था नास्ति अतः ते रात्रिविश्रामस्य व्यवस्थां कर्तुं न शक्तवन्तः अस्माकं समीपे छात्रावासव्यवस्था अपि आसीत् अतः अस्माभिः रात्रिविश्रामस्य व्यवस्था अपि अत्र कल्पिता अहं प्रथमे दिने यथा उक्तवान् आसम् यस्य वर्गस्य संकल्पना विषये उद्घाटनसमारोहे यत् वयं सर्वे संस्कृतशिक्षकाः भविष्यामः चेत् संस्कृतशिक्षकरूपेण वयं केवलं यदा अस्माकं मुखे भाषा न भवति केवलं रटनमस्ति किन्तु संस्कृतमाध्यमेन तस्य सङ्क्रमणं कर्तुं तस्य सम्प्रेषणं कर्तुं सामर्थ्यं यदि अस्माकं नास्ति तर्हि अस्माकं संस्कृतशिक्षकरूपेण कार्यकरणस्य औचित्यं न भवति संस्कृतशिक्षकरूपेण कार्यं करणीयं चेत् न्यूनातिन्यूनं मुखे तु संस्कृतं स्यात् संस्कृतसंस्थायां कार्यं करणीयं चेत् मुखे तु संस्कृतं स्यात् कस्यापि विषयस्य शिक्षकः भवतु भवान् किन्तु यदि भवान् संस्कृतसंस्थायाम् अस्ति चेत् भवतां मुखे संस्कृतं स्यात् एकः अंशः बहुभ्यः वर्षेभ्यः एवमपि प्रतीयते स्म यत् अस्माकं परिसरस्य वातावरणं संस्कृतमयं भवेत् किन्तु छात्राः अपि केचन ये समर्थाः छात्राः आसन् ते अपि न वदन्ति स्म येषां सामर्थ्यमस्ति ते अपि अत्र संस्कृतं न वदन्ति ते अपि परस्परं हिन्द्यामेव वार्तालापं कुर्वन्ति यतोहि भवन्तः वर्षचतुष्टयस्य समयं दत्तवन्तः ये शास्त्रीं कर्तुम् आगतवन्तः ते वर्षत्रयस्य समयं दत्तवन्तः किमर्थं गृहजनाः अत्र प्रेषितवन्तः यत् भवतां मुखे संस्कृतं स्यात् भवताम् आचरणे संस्कृतं स्यात् भवतां जीवने संस्कृतं स्यात् तत् सर्वं कथम् आगच्छेत् तदपि मनसि आसीत् ITEP इति एकः अवसरः तदर्थम् एषः दीक्षारम्भः एकः अवसरः मम प्रसन्नता अस्ति इदानीम् अनुभवकथनेनपि अन्यथा अहं तु पृष्ठतः अपि फीड्बैक् स्वीकरोमि बहुभ्यः यं कमपि गृहीत्वा अहं पृच्छामि तो अन्यथा अपि सर्वे वदन्ति यत् छात्रावासे अपि संस्कृतम् इदानीं चलति तत्र कोऽपि शिक्षकः न भवति तथापि संस्कृतं चलति शिक्षकाणां पुरतः वदन्ति इति भिन्नः विषयः किन्तु शिक्षकाणां परोक्षे अपि भवन्तः संस्कृतं वदन्ति इति अस्माकं ध्येयमासीत् तद् इदानीम् आरब्धं किन्तु एतद् दीक्षारम्भ समारोहस्य सम्पूर्तिः अस्ति संस्कृत सम्भाषणस्य सम्पूर्तिः नास्ति संस्कृत सम्भाषणस्य तु आरम्भः अस्ति इदानीं भवन्तः सम्पूर्ण किं विद्यापीठस्य एव न परिसरस्य एव न शनैः प्रयत्नं करिष्यन्ति चेत् बेच् अस्ति मम तु एषा अपेक्षा अस्ति यत् अग्रिमवर्षे या नूतना बेच् आगच्छति ITEP इत्यस्य तस्य प्रशिक्षकाः अपि भवन्तः भवन्तु तथा सामर्थ्यम् अवश्यम् एवं नास्ति यत् केवलं स्वस्यैव सम्भाषणम् अग्रिमवर्षे ये भवतां जूनियर्स् आगच्छन्ति तेषां प्रशिक्षणव्यवस्था अपि भवद्भिः करणीया तेषां कक्षायां गत्वा पाठनमपि भवद्भिः करणीयं तथा एकस्मिन् वर्षे सामर्थ्यं इदानीं 6 मासाः सन्ति इदानीं तु केवलं सम्भाषणस्य आरम्भः इदानीम् अस्मिन् सत्रार्धे अहं पूर्वमेव उक्तवान् प्रथमसत्रार्धे सर्वेषां मुखे सम्यक् शुद्धं परिशुद्धं संस्कृतम् आगच्छेत् अग्रिमसत्रार्धे किं द्वितीयसत्रार्धे अन्या भाषा का सा द्वितीयसत्रार्धे संस्कृतज्ञानां मुखे आङ्ग्लभाषा अपि स्यात्
एषा अस्माकं परिकल्पना। अतः एकस्मिन् वर्षे आङ्ग्ले संस्कृते च उभयतः अपि भवतां दर्शिता। इदानीं वस्तुतः योगः, नाट्यं, शास्त्रं, शास्त्राध्ययनं, सम्भाषणं सर्वमपि अत्र प्रदर्शितं भवति। अस्मिन् वर्गे अपि सर्वेषाम् अध्ययनम् अध्यापनं भवद्भिः कृतमेव अस्ति। अतः एवं सर्वं दृष्ट्वा इति प्रतीयते संस्कृतं केवलम् एका भाषा नास्ति, संस्कृतं केवलम् एकः विषयः नास्ति। संस्कृतं किमस्ति? संस्कृते जीवनं परिवर्तयितुं, जीवनस्य परिवर्तनं कर्तुं सामर्थ्यमस्ति। तत् सामर्थ्यम् अस्मिन् लघु प्रयत्ने, लघु वर्गे भवन्तः प्रदर्शितवन्तः। भवतां जीवने परिवर्तनम् आगतमस्ति तत् सामर्थ्यं, तद् यत् परिवर्तनम् आगतं तस्य निरन्तर्यं भवेत्, तस्य अनुवर्तनं भवेत्। अग्रे अपि भवतां जीवने एतत् सर्वं सम्यक्तया चलेत्। तदा यदा अग्रे एतत् सर्वं भविष्यति तदैव रचयेम संस्कृत भवनं यत् नाटकं कृतं तस्य वस्तुतः सिद्धिः भवितुम् अर्हति। अस्मिन् अवसरे अहम् अधिकं न वक्ष्यामि। अहं वा तु वर्षचतुष्टयं भवद्भिः सह अस्मि, यदि स्थानान्तरणं न भवति चेत् अतः चिन्ता नास्ति। किन्तु अद्य अस्माकं कृते अवसरः अस्ति। अस्माकम् अखिल भारत संगठन मन्त्रिणः अस्माकं मध्ये सन्ति सौभाग्यात्। अतः तेषामेव प्रेरणावशात् वयं श्रोतुम् अत्र उपस्थिताः। ते एव अस्माभिः अग्रे किं करणीयं, कथं करणीयं, यत् क्रियते तत् सम्यक् क्रियते न वा, यत् अग्रे किं करणीयं तदर्थं मार्गदर्शनं ते दास्यन्ति। अतः तेषां कृते एव स्थानं, समयं सर्वं त्यक्त्वा इदानीमेव अहं विरमामि। धन्यवादः। धर्मे गच्छति, धर्मेण सह अस्माकं सम्बन्धः भवति, तत्तु सर्वेषां भवति। गृहात् आगता, इदानीम् अहं प्रसन्नचित्तरूपेण उपविष्टः अस्मि, गृहे कश्चित् कष्टे पतिता, स्वाभाविकं धर्मकारणात् संवेदना जागृता। किन्तु राष्ट्रधर्मस्य विषये वयं किञ्चित् अवलोकनं कुर्मः तु प्रायः आभारते मम प्रवासः चलति। कन्याकुमारीतः काश्मीर पर्यन्तम्, अटकतः कटक पर्यन्तम्। समाजस्य का स्थितिः अस्ति? बंगाल पश्यामः, केरलं पश्यामः, तमिळ्नाडु पश्यामः, पञ्जाब पश्यामः, संस्कृतमेव नास्ति। संस्कृतविषये चिन्तनमपि कर्तुं न पारयन्ति जनाः। कारणं किं? तथा स्थितिः जागृता अस्ति। एतत् सर्वम् ऐक्यभावम् आनेतुम् अस्माभिः किञ्चित् नूतनं करणीयम्। भगवान् आदिशङ्कराचार्येण यद् प्रदर्शितं पूर्वं तस्य क्रियान्वयनम् अस्माभिः इदानीं साधनीयम्। विभिन्न क्षेत्रेषु पीठानाम् आरोपणं जातम् आसीत्। बद्रीनाथ अस्ति उत्तराखण्डे, किन्तु तत्र रावल केरलतः भवति। अर्चकः मलयाली, किमर्थमेवं कारितमासीत्? उदाहरणं तु मेलनं संस्कृतेन वयं बहु किमपि साधितुं शक्नुमः, एकं। द्वितीयं यूथ बहु किमपि कर्तुं शक्नोति। यूनां मध्ये यदि अस्माकं चिन्तनं गच्छति, विजन् अस्ति यदि, तो नवाचारः बहु किमपि आनेतुं शक्नुमः, नूतनं बहु किमपि कर्तुं शक्नुमः। कारणं किं? तेषां पार्श्वे समयोऽपि भवति, ऊर्जोऽपि भवति, मेधा अपि भवति। तो मेधामथनस्य कार्यकालः युवानः। यदि एते कुर्वन्ति बहु शीघ्रं परिवर्तनं भवति। तो लघु लघु परिवर्तनानि आनीतव्यानि समाजे। वयं भविष्यस्य नायकाः। अत्र सोपानपञ्चकं भवन्ति। कर्मकराः, शिक्षकाः, प्रबन्धकाः, नायकाः, परिव्राजकाः। तो परिव्राजकपर्यन्तं वयं गच्छामः वा न गच्छामः, किन्तु न्यूनातिन्यूनं नायकत्वम् अस्माकं हस्ते यदि आगच्छति तर्हि वयं व्यवस्था परिवर्तनं कर्तुं सक्षमः भवामः। तो नायकत्वं कदा आगच्छति? तो आचार्याः, अस्माकं ज्येष्ठाः एते सर्वे वदन्ति सर्वदा अध्ययनं करणीयं। डिग्री स्वीकरणमिति महत्त्वपूर्णं नास्ति। राष्ट्रीय स्वयंसेवक संघस्य प्रचारकः अस्ति।
वरिष्ठ प्रचारकः महोदयः अस्ति। भिन्न भिन्न दायित्वेषु महोदयः आसीत्। आदौ मध्यभारतप्रान्ते आसीत् महोदयः, अनन्तरं महाकौशलस्यापि दायित्वम् आसीत्। उत्तरक्षेत्रस्य सङ्गठनमन्त्रिरूपेण महोदयः मायाः अग्निर्जप्पाशोभिषदेनो देवा अवचागमन्निः भद्रं गणेशयामदेवा भद्रं पश्येमाक्षभिर्जत्राः इति ऐरङ्गैस्तुष्टुभागं दत्तानो विरसे ब्रह्मावन्दमानस्तदाशास्ते जजमानो हविः अहेडमानो वरुणेहवोद्युरुसखुं समान आयुः प्रमोखीः स्वस्ति न इन्द्रो स्वस्ति न गायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैकं सर्वं ददाम्यहम् संस्कृतस्य सदावत्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यदन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। पठामि संस्कृतं नित्यम् पठामि संस्कृतं नित्यम् वदामि नवदृढसङ्कल्पम् वितरन्तो नवसन्देशम् घटयामो नवसङ्घटनम् रचयामो नवमितिहासम् कृत्वा नवदृढसङ्कल्पम् नवमनवन्तरशिल्पिनः राष्ट्रसमुन्नतिकाङ्क्षिणः त्यागधनाकार्यैकर्ताः कृतिनिपुणाः वयमभिसन्नाः कृत्वा नवदृढसङ्कल्पम् वेदभावनानिराशयन्तः दीनदरिद्रान् समुद्धरन्तः दुःखवितप्तान् समाश्वसन्तः कृतसङ्कल्पान् सदा स्मरन्तः कृत्वा नवदृढसङ्कल्पम् ज्ञानं संशयति वाणी यत्र च बाला देवी स्वरूपा यत्र जवाला देवी स्वरूपा बालाः सर्वे श्रीरामा बाला सर्वे श्रीरामा बालाः सर्वे श्रीरामा बाला सर्वे श्रीरामा यत्र हि नैव त्वदेवी मोहः यत्र हि नैव त्वदेवी मोहः युद्धरताणां वीराणां युद्धरताणां वीराणां राष्ट्रसमुन्नतिकाङ्क्षिणः त्यागधनाः कार्यैकर्ता कृतिनिपुणाः वयमविषण्णाः
कृति निपुणा वयमविषण् दुःख वितप्तान् समाश्वसन्तः कृतसङ्कल्पा